श्री अच्युताष्टकम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम्। इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दनं सन्दधे। विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणी रागिणे जानके जानये। वल्लवी वल्लभार्यार्चितायात्मने कंसविध्वंसिने वंशिने ते नमः। कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजित श्रीनिधे। अच्युतानन्त हे माधवाध्योक्षज द्वारकानायक द्रौपदी रक्षक। राक्षसशोभितः सीतया शोभितो दण्डकारण्यभूपुण्यताकारणः। लक्ष्मणेनान्वितो वानरः सेवितो गस्तसम्पूजितो राघवः पातु माम्। धेनुकारिष्टको निष्टकृद्वेक्षिणां केशिहा कंसहृद् वंशिकावादकः। पूतनाकोपकः शूरजाखेलनो बालगोपालकः पातु मां सर्वदा। विधुदुद्योतवत् प्रस्फुरद्वाशसं प्राविडम्भोदवत् प्रोलसद्विग्रहं। वन्यया मालया शोभितोरःस्थलं लोहिताङ्घ्रिद्वयं वारिजाख्यं भजे। कुञ्चितः कुन्तलैर्भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयोः। हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषः सस्पृहं। वृत्ततः सुन्दरं कर्ति विश्वम्भरस्तस्य वश्यो हरिर्जायते सत्वरम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। श्रीप्रचेतस ऊचुः। नमस्ते केशवायैव नमस्ते भूतभावन निराकाराय कृष्णाय विष्णवे प्रभविष्णवे। आदिमध्यान्तहीनाय वासुदेवाय ते नमः। सर्वाज्ञानविनाशाय ज्ञानदात्रे कृपालवे। लक्ष्मीपते नमस्तुभ्यं भक्तसंरक्षकाय च भक्तिप्रियाय देवाय शेषशायिन् नमोऽस्तु ते। भुक्तिमुक्तिप्रदायैव विकुण्ठपतये नमः। नारायणाय शान्ताय सत्त्वयुक्ताय ते नमः। वयं सपितरो धन्या। यः प्रदिष्टो जनार्दनः। वरं देहि विशेषेण सृष्टिसामर्थ्यदायकम्। एवं स्तुतः प्रसन्नात्मा तानुवाच स्वयं हरिः। सामर्थ्यमतुलं सृष्टो भविष्यति च वः सुखम्। तपसा सिद्धरूपाश्च भवन्तो नात्र संशयः। यदिच्छत् तद्वः सफलं प्रभविष्यति। भवत्कृतमिदं स्तोत्रं भुक्तिमुक्तिप्रदं भवेत्। पठतां शृण्वतां चैव मत्प्रसादकरं परम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम्। इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दनं सन्दधे। विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणी रागिणे जानके जानये। वल्लवी वल्लभार्यार्चितायात्मने कंसविध्वंसिने वंशिने ते नमः। कृष्ण गोविंद हे राम नारायण श्रीपते वासुदेवाजित श्रीनिधे। अच्युतानन्त हे माधवाध्योक्षज द्वारकानायक द्रौपदी रक्षक। राक्षसशोभितः सीतया शोभितो दण्डकारण्यभूपुण्यताकारणः। लक्ष्मणेनान्वितो वानरः सेवितो गस्तसम्पूजितो राघवः पातु माम्। धेनुकारिष्टको निष्टकृद्वेक्षिणां केशिहा कंसहृद् वंशिकावादकः। पूतनाकोपकः शूरजाखेलनो बालगोपालकः पातु मां सर्वदा। विधुदुद्योतवत् प्रस्फुरद्वाससं प्राविडम्भोदवत् प्रोलसद्विग्रहं। वन्यया मालया शोभितोरःस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। कुञ्चितः कुन्तलैर्भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयोः। हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषः सस्पृहं। वृत्ततः सुन्दरं कर्ति विश्वम्भरस्तस्य वश्यो हरिर्जायते सत्वरम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। श्रीप्रचेतस ऊचुः। नमस्ते केशवायैव नमस्ते भूतभावन निराकाराय कृष्णाय विष्णवे प्रभविष्णवे। आदिमध्यान्तहीनाय वासुदेवाय ते नमः। सर्वाज्ञानविनाशाय ज्ञानदात्रे कृपालवे। लक्ष्मीपते नमस्तुभ्यं भक्तसंरक्षकाय च भक्तिप्रियाय देवाय शेषशायिन्नमोऽस्तु ते। भुक्तिमुक्तिप्रदायैव विकुण्ठपतये नमः। नारायणाय शान्ताय सत्त्वयुक्ताय ते नमः। वयं सपितरो धन्या यः प्रदिष्टो जनार्दनः। वरं देहि विशेषेण सृष्टिसामर्थ्यदायकम्। एवं स्तुतः प्रसन्नात्मा तानुवाच स्वयं हरिः। सामर्थ्यमतुलं सृष्टो भविष्यति च वः सुखम्। तपसा सिद्धरूपाश्च भवन्तो नात्र संशयः। यदिच्छत्तद्वः सफलं प्रभविष्यति। भवत्कृतमिदं स्तोत्रं भुक्तिमुक्तिप्रदं भवेत्। पठतां शृण्वतां चैव मत्प्रसादकरं परम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम्। इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दनं सन्दधे। विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणी रागिणे जानके जानये। वल्लवी वल्लभार्यार्चितायात्मने कंसविध्वंसिने वंशिने ते नमः। कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजित श्रीनिधे। अच्युतानन्त हे माधवाध्योक्षज द्वारकानायक द्रौपदी रक्षक। राक्षसशोभितः सीतया शोभितो दण्डकारण्यभूपुण्यताकारणः। लक्ष्मणेनान्वितो वानरः सेवितो गस्तसम्पूजितो राघवः पातु माम्। धेनुकारिष्टको निष्टकृद्वेक्षिणां केशिहा कंसहृद् वंशिकावादकः। पूतनाकोपकः शूरजाखेलनो बालगोपालकः पातु मां सर्वदा। विधुदुद्योतवत् प्रस्फुरद्वाससं प्राविडं बोधवत् प्रोलसद्विग्रहं। वन्यया मालया शोभितोरःस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। कुञ्चितः कुन्तलैर्भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयोः। हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेतिष्टदं प्रेमतः प्रत्यहं पुरुषः सस्पृहं। वृत्ततः सुन्दरं कर्ति विश्वम्भरस्तस्य वश्यो हरिर्जायते सत्वरम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। श्रीप्रचेतस ऊचुः। नमस्ते केशवायैव नमस्ते भूतभावन निराकाराय कृष्णाय विष्णवे प्रभविष्णवे। आदिमध्यान्तहीनाय वासुदेवाय ते नमः। सर्वाज्ञानविनाशाय ज्ञानदात्रे कृपालवे। लक्ष्मीपते नमस्तुभ्यं भक्तसंरक्षकाय च भक्तिप्रियाय देवाय शेषशायिन् नमोऽस्तु ते। भुक्तिमुक्तिप्रदायैव विकुण्ठपतये नमः। नारायणाय शान्ताय सत्त्वयुक्ताय ते नमः। वयं सपितरो धन्या यः प्रदिष्टो जनार्दनः। वरं देहि विशेषेण सृष्टिसामर्थ्यदायकम्। एवं स्तुतः प्रसन्नात्मा तानुवाच स्वयं हरिः। सामर्थ्यमतुलं सृष्टो भविष्यति च वः सुखम्। तपसा सिद्धरूपाश्च भवन्तो नात्र संशयः। यदिच्छत् तद्वः सफलं प्रभविष्यति। भवत्कृतमिदं स्तोत्रं भुक्तिमुक्तिप्रदं भवेत्। पठतां शृण्वतां चैव मत्प्रसादकरं परम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम्। इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दनं सन्दधे। विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणी रागिणे जानकी जानये। वल्लवी वल्लभार्यार्चितायात्मने कंसविध्वंसिने वंशिने ते नमः। कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजित श्रीनिधे। अच्युतानन्त हे माधवाध्योक्षज द्वारकानायक द्रौपदी रक्षक। राक्षसशोभितः सीतया शोभितो दण्डकारण्यभूपुण्यताकारणः। लक्ष्मणेनान्वितो वानरः सेवितो गस्तसम्पूजितो राघवः पातु माम्। धेनुकारिष्टको निष्टकृद्वेक्षिणां केशिहा कंसहृत् वंशिकावादकः। पूतनाकोपकः शूरजाखेलनो बालगोपालकः पातु मां सर्वदा। विधुदुद्योतवत् प्रस्फुरद्वाससं प्राविडम्भोदवत् प्रोलसद्विग्रहं। वन्यया मालया शोभितोरःस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। कुञ्चितः कुन्तलैर्भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयोः हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषः सस्पृहं वृत्ततः सुन्दरं कर्ति विश्वम्भरस्तस्य वश्यो हरिर्जायते सत्वरम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। श्रीप्रचेतस ऊचुः। नमस्ते केशवायैव नमस्ते भूतभावन निराकाराय कृष्णाय विष्णवे प्रभविष्णवे आदिमध्यान्तहीनाय वासुदेवाय ते नमः। सर्वाज्ञानविनाशाय ज्ञानदात्रे कृपालवे लक्ष्मीपते नमस्तुभ्यं भक्तसंरक्षकाय च भक्तिप्रियाय देवाय शेषशायिन् नमोऽस्तु ते। भुक्तिमुक्तिप्रदायैव विकुण्ठपतये नमः। नारायणाय शान्ताय सत्त्वयुक्ताय ते नमः। वयं सपितरो धन्या यः प्रदिष्टो जनार्दनः वरं देहि विशेषेण सृष्टिसामर्थ्यदायकम्। एवं स्तुतः प्रसन्नात्मा तानुवाच स्वयं हरिः सामर्थ्यमतुलं सृष्टो भविष्यति च वः सुखम्। तपसा सिद्धरूपाश्च भवन्तो नात्र संशयः यदिच्छत्तद्वः सफलं प्रभविष्यति। भवत्कृतमिदं स्तोत्रं भुक्तिमुक्तिप्रदं भवेत् पठतां शृण्वतां चैव मत्प्रसादकरं परम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम्। इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दनं सन्दधे। विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणी रागिणे जानके जानये। वल्लवी वल्लभार्यार्चितायात्मने कंसविध्वंसिने वंशिने ते नमः। कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजित श्रीनिधे। अच्युतानन्त हे माधवाध्योक्षज द्वारकानायक द्रौपदी रक्षक। राक्षसशोभितः सीतया शोभितो दण्डकारण्यभूपुण्यताकारणः। लक्ष्मणेनान्वितो वानरः सेवितो गस्तसम्पूजितो राघवः पातु माम्। धेनुकारिष्टको निष्टकृद्वेक्षिणां केशिहा कंसहृत् वंशिकावादकः पूतनाकोपकः शूरजाखेलनो बालगोपालकः पातु मां सर्वदा। विधुदुद्योतवत् प्रस्फुरद्वाशसं प्राविडम्भोदवत् प्रोलसद्विग्रहं वन्यया मालया शोभितोरःस्थलं लोहिताङ्घ्रिद्वयं वारिजाख्यं भजे। कुञ्चितः कुन्तलैर्भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयोः हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषः सस्पृहं वृत्ततः सुन्दरं कर्ति विश्वम्भरस्तस्य वश्यो हरिर्जायते सत्वरम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। श्रीप्रचेतस ऊचुः। नमस्ते केशवायैव नमस्ते भूतभावन निराकाराय कृष्णाय विष्णवे प्रभविष्णवे आदिमध्यान्तहीनाय वासुदेवाय ते नमः। सर्वाज्ञानविनाशाय ज्ञानदात्रे कृपालवे लक्ष्मीपते नमस्तुभ्यं भक्तसंरक्षकाय च भक्तिप्रियाय देवाय शेषशायिन् नमोऽस्तु ते। भुक्तिमुक्तिप्रदायैव विकुण्ठपतये नमः। नारायणाय शान्ताय सत्त्वयुक्ताय ते नमः। वयं सपितरो धन्या यः प्रदिष्टो जनार्दनः। वरं देहि विशेषेण सृष्टिसामर्थ्यदायकम्। एवं स्तुतः प्रसन्नात्मा तानुवाच स्वयं हरिः। सामर्थ्यमतुलं सृष्टो भविष्यति च वः सुखम्। तपसा सिद्धरूपाश्च भवन्तो नात्र संशयः। यदिच्छत् तद्वः सफलं प्रभविष्यति। भवत्कृतमिदं स्तोत्रं भुक्तिमुक्तिप्रदं भवेत्। पठतां शृण्वतां चैव मत्प्रसादकरं परम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम्। इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दनं सन्दधे। विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणी रागिणे जानके जानये। वल्लवी वल्लभार्यार्चितायात्मने कंसविध्वंसिने वंशिने ते नमः। कृष्ण गोविंद हे राम नारायण श्रीपते वासुदेवाजित श्रीनिधे। अच्युतानंत हे माधवाध्योक्षज द्वारकानायक द्रौपदी रक्षक। राक्षसशोभितः सीतया शोभितो दण्डकारण्यभूपुण्यताकारणः। लक्ष्मणेनान्वितो वानरः सेवितो गस्तसम्पूजितो राघवः पातु माम्। धेनुकारिष्टको निष्टकृद्वेक्षिणां केशिहा कंसहृत् वंशिकावादकः। पूतनाकोपकः शूरजाखेलनो बालगोपालकः पातु मां सर्वदा। विधुदुद्योतवत् प्रस्फुरद्वाशसं प्राविडम्भोदवत् प्रोलसद्विग्रहं। वन्यया मालया शोभितोरःस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। कुञ्चितः कुन्तलैर्भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयोः। हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषः सस्पृहं। वृत्ततः सुन्दरं कर्ति विश्वम्भरस्तस्य वश्यो हरिर्जायते सत्वरम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। श्रीप्रचेतस ऊचुः। नमस्ते केशवायैव नमस्ते भूतभावन निराकाराय कृष्णाय विष्णवे प्रभविष्णवे। आदिमध्यान्तहीनाय वासुदेवाय ते नमः। सर्वाज्ञानविनाशाय ज्ञानदात्रे कृपालवे। लक्ष्मीपते नमस्तुभ्यं भक्तसंरक्षकाय च भक्तिप्रियाय देवाय शेषशायिन् नमोऽस्तु ते। भुक्तिमुक्तिप्रदायैव विकुण्ठपतये नमः। नारायणाय शान्ताय सत्त्वयुक्ताय ते नमः। वयं सपितरो धन्या यः प्रदिष्टो जनार्दनः। वरं देहि विशेषेण सृष्टिसामर्थ्यदायकम्। एवं स्तुतः प्रसन्नात्मा तानुवाच स्वयं हरिः। सामर्थ्यमतुलं सृष्टो भविष्यति च वः सुखम्। तपसा सिद्धरूपाश्च भवन्तो नात्र संशयः। यदिच्छत्तद्वः सफलं प्रभविष्यति। भवत्कृतमिदं स्तोत्रं भुक्तिमुक्तिप्रदं भवेत्। पठतां शृण्वतां चैव मत्प्रसादकरं परम्।